मयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रौत्रार्हणतीजनैर्गण्यैर्महर्षिभिरहर्तिगम् मोष्टूयमानोक्तिगुणविजयतेतराम्। एवं वयं ह्यः सप्तम्यां जनेर्डः इति सूत्रपर्यन्तं चर्चां कृतवन्तः। सप्तम्यां जनेर्डः इति तत्र सूत्रं प्रतिपादितं। तदनन्तरम् इदानीम् अग्रिमं सूत्रमस्ति तत्रापि इतोपि एकं रूपम् इतोपि अस्ति। मन्तुरायां जातः मन्तुरजः इत्यपि इतोपि एकम् उदाहरणम् अस्ति। मन्दुरायां जातः मन्दुरजः। मन्दुरा नाम अश्वशाला। मन्दुरा नाम अश्वानां तत्र स्थानं भवति अश्वशाला। मन्दुरायां जातः इत्यर्थे मन्दुरा इति शब्दात् किं भवति? मन्दुरा ङि सप्तमी एकवचनं मन्दुरायां। तर्हि मन्दुरा ङि इति स्थिते जन धातु सप्तम्यां जनेर्डः इति डप् प्रत्ययः तत्र एवं सरोज इव सरसिज इव तत्रापि एवं भवति। किं किं भवति तत्र पश्यतु। यदा अत्र मन्दुरा ङि इति भवति। मन्दुरा ङि इति भवति चेत् तत्र किं किं भवति इति पश्यामः। तत्र पूर्ववत् मन्दुरा ङि प्रत्ययः अनन्तरं जन धातु तदनन्तरं तत्र डप् प्रत्ययः एवमस्ति। तर्हि यदा पूर्वोक्तप्रकारेण सर्वलोपादिकम् अनन्तरं तत्र एतत् सर्वं भवति अनुबन्धलोपः इत्यादिकं भवति चेत् मन्दुरा इति भवति ङि इत्यस्य लोपः भवति। तदनन्तरं जनधातोः टेः लोपः भवति। टेः लोपः भवति चेत् ज इति अवशिष्येत डप् प्रत्ययस्य अकारः। तर्हि तद्वयं मिलित्वा ज इति मन्दुराज इति भवति। तत्र मन्दुराज इति स्थिते ज्ञापोः सप्ज्ञा छन्दसोर्बहुलम् इति तस्य उल्लेखः आचार्यः तत्र ज्ञापोः इति दत्तवान् अस्ति। तत्र ज्ञापोः इति ह्रस्वः इति ज्ञापोः इति ह्रस्वः इति आचार्यः तत्र एवमस्ति। तत्र सूत्रम् एकवारं पश्यामः। तत्र किमस्ति ज्ञापोः इति सूत्रमस्ति खलु। तदेकवारम् अहं दर्शयामि भवताम् अवगमनाय। ज्ञापोः एकक्षणं। ज्ञापो सप्ज्ञा छन्दसोर्बहुलम् इति सूत्रम्। ज्ञापो सप्ज्ञा छन्दसोर्बहुलम् इति तत्र सूत्रमस्ति। एकक्षणं भवन्तः नोट् कृत्वा स्थापयितुं शक्नुवन्ति। तत्र ज्ञापोः सप्ज्ञा छन्दसोः बहुलम् इति अस्ति। तत्र ज्ञापोः सप्ज्ञा छन्दसोः बहुलम् इति सूत्रेण ञन्तस्य आपन्तस्य च सप्ज्ञा छन्दसोः बहुलं ह्रस्वो भवति इति अस्ति। बहुलं ह्रस्वो भवति इति उक्तम्। अर्थात् विकल्पेन ह्रस्वः भवति।
तत्र यदा रेवतीपुत्रः, रोहिणीपुत्रः, भरणीपुत्रः इत्यादि उदाहरणानि तत्र दत्तानि सन्ति। कस्यापि बहु ध्वनिः श्रूयते, किञ्चित् कृपया म्यूट् कुर्वन्तु। कृपया स्वस्व एतत् मोबैल् डिवैस् मध्ये कृपया म्यूट् कुर्वन्तु भवन्तः। यदा यदा कदाचित् भवन्तः आगच्छति तदा तद् अन्म्यूट् एव आयाति, तदा सत्वरं म्यूट् करणीयं। तर्हि किञ्चित् मम अन्यथा कष्टं भवति अतः। एकक्षणम्। अस्तु, तर्हि संज्ञापोः संज्ञाछन्दसोर्बहुळम् इति सूत्रेण मन्दुरा शब्दस्य ह्रस्वः भवति। मन्दुरा इति इत्यस्य स्थाने ह्रस्वः भवति चेत् एवं भवति, मन्दुर इति भवति, मन्दुरज इति भवति, मन्दुरज इति भवति। पश्यतु, मन्दुरायां जातः इति मन्दुरज इति भवति। तस्मात् सुप्रत्यये तदनन्तरं ऋत्वे विसर्गे मन्दुरजः इति भवति रूपं। तदेकं रूपं वयं ह्यः वयं तत्र न कृतवन्तः, अस्माकं समयाभावात् इति एकम् उदाहरणं तत्र इतोपि एवम् आसीत्। तद् इदानीं समाप्तम्। इदानीं तत् सूत्रम् इदानीम् अत्र समाप्यते। सप्तम्यां जनेर्डः इति सरसिजम् इति उदाहरणं दत्तं। मन्दुरायां जातो मन्दुरजः, ज्ञापो इति ह्रस्वः, ज्ञापो इति ह्रस्वः। तदेव तत्र इदानीम् अहम् उक्तवान्, ज्ञापो संज्ञाछन्दसोर्बहुळम् इति सूत्रस्य उल्लेखम् आचार्यः अत्र कृतवान्। तावत् अग्रिमं सूत्रं पञ्चम्यजातौ इति अग्रिमं सूत्रं। पञ्चम्यजातौ इति सूत्रमस्ति। पञ्चम्यजातौ तत्र किमस्ति सूत्रं? पञ्चम्यजातौ इत्यत्र डप् प्रत्ययविधायकं सूत्रमेव अस्ति। डप् प्रत्ययविधायकं सूत्रमस्ति। जन धातोः एव विषयः अस्ति। तत्र अजातौ इति उक्तमस्ति। न जातिः अजातिः, न जातिः अजातिः, तस्याम् अजातौ इति सप्तमी एकवचनम्। अजातौ इति सप्तमी एकवचनं। न जातिः अजातिः, अजात तस्याम् इति अजातौ इति। तदनन्तरं पुनः पञ्चम्याम् इति शब्दः, पञ्चम्याम् इति शब्दोऽपि सप्तम्यन्तं भवति। सप्तम्यां जनेर्डः इति सूत्रात् जनेर्डः इति अनुवर्तते। जनेः डः इति अनुवर्तते, कृत् इति अनुवर्तते। प्रत्ययः परश्च आद्युदात्तश्च धातोः भूते। एतत् सर्वं यथा पूर्वम् अधिकाराः, भूतार्थवृत्ति, भूतकालार्थं दर्शयति। तर्हि पञ्चम्याम् इति उक्तम्, अनन्तरम् अजातौ इति उक्तम्। सूत्रार्थः पञ्चम्यन्ते उपपते, अर्थात् उपपदं पञ्चम्यन्तं भवेत्। पञ्चम्यन्त उपपते जातिवर्जिते, तत्र जातिवाचक जातशब्दवर्जिते, जातिशब्दवर्जितः, जातिशब्दः न भवेत्, जातिशब्दवर्जिते पञ्चम्यन्ते उपपते जनेः, जनधातोः डप् प्रत्ययः भवति इति सूत्रार्थः। पञ्चम्यन्ते उपपदे जातिवर्जिते, अर्थात् मन सिद्धान्तकौमुदीं पश्यतु, जातिवर्जिते पञ्चम्यन्ते उपपदे जनेः डः स्यात्। अत्र अस्ति जातिशब्दवर्जिते इति उक्तं। जातिशब्दवर्जिते पञ्चम्यन्ते उपपदे जनेः डप् प्रत्ययः स्यात् इति उक्तं। काशिकायाम् एवं दत्तमस्ति, पञ्चम्यन्त उपपदे जातिवर्जिते जनेः डः प्रत्ययः भवति इति उक्तमस्ति। समानमेव विवरणम्, अधिकभेदः नास्ति। अन्यदापि अर्थे तु कुत्रापि भेदः नास्ति, केवलं शब्देषु भेदः भवति,
तावदेव। मनोरमायां तथा विवरणमधिकं किमपि विशेषतया वक्तव्यं तथा किमपि न दृश्यते। भूतार्थादिति शेषः, भूतार्थवृत्तेः इति शेषः, तत्तु वयं जानीमः, वयम् अधिकारसन्दर्भे उक्तवन्तः भूतार्थवृत्तेः इति। तदनन्तरं पुनः किमस्ति, बुद्धि, तत्र उदाहरणं पश्यामः, तावदेव तत्र वक्तव्यमस्ति। जनधातु, जनधातु वयं पूर्वं दृष्टवन्तः, तेन कारणेन तस्मिन् विषये इदानीं धातुपरिचयः इति विशेषविषयः नास्ति। तत्र किं किम् अस्ति इति पश्यामः। उदाहरणं, तत्र एकम् उदाहरणमस्ति, संस्कारजः इति उदाहरणमस्ति। संस्कारजः इति संस्कारात् जातः, संस्कारात् जातः इति लौकिकविग्रहः। संस्कारात् जातः इति लौकिकविग्रहः। तत्र संस्कारात् इति पञ्चमी, पञ्चमी एकवचनं, जातिवाचकशब्दः नास्ति। तस्मात् एवं भवति, संस्कारात् जातः इति अस्ति खलु। तर्हि संस्कारात् जातः इत्यत्र किं भवति, प्रत्ययः कः भवति, ङसि प्रत्ययः भवति। पञ्चमी ङसि प्रत्ययः, ङसिभ्यां भ्यस्। एवं तत्र भवति, एवं अलौकिकविग्रहः। संस्कार ङसि प्रत्ययः, पञ्चमी एकवचनस्य प्रत्ययः ङसि, संस्कारात् इति अस्ति खलु। संस्कारात् इति वदति चेत् संस्कार प्लस् ङसि, संस्कारात्। तर्हि जन धातु अनन्तरं ढ प्रत्ययः। तर्हि तत्र किं भवति, संस्कार इति भवति, ङसि प्रत्ययस्य लोपः भवति। यथा पूर्वं सर्वं जनधातोः तत्र टि लोपः भवति। टि लोपः भवति चेत् किं भवति, ज इति भवति, ज इति भवति। अनन्तरं ड प्रत्ययस्य डकारलोपे अ इति भवति। संस्कार ज अ इति भवति, मिलित्वा संस्कारज इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः, सुप्रत्यये ऋत्वे विसर्गे संस्कारजः इति रूपं भवति। संस्कारजः इति रूपं भवति। इति प्रथम एकवचनं। संस्कारजः, संस्कारजौ, संस्कारजाः इति संस्कारतः उत्पन्नः इत्यर्थः इति। इतोपि एकम् उदाहरणमस्ति, अदृष्टजः, अदृष्टात् जातः, अदृष्टात् जातः इति लौकिकविग्रहः। अदृष्टात् जातः, अदृष्टं फलम् इति यथा पुण्यपापादिकं, पुण्यपापरूप अदृष्टात् उत्पन्नम् इत्यर्थः। पुण्यं पापं वा सर्वम् अदृष्टमस्ति। तत्र अदृष्टात् जातः, अदृष्टात् जातः इत्यर्थे अदृष्टात् जातः समानमस्ति। तत्रापि प्रक्रिया इति तथा किमपि नास्ति, केवलम् एतद् द्रष्टव्यमस्ति। पश्यतु, एकक्षणं, शब्दस्य मुद्रणं किञ्चित् कठिनं। दृ अदृष्टम् इति अस्ति खलु। एवं भवति, अदृष्ट अनन्तरम् अन्य सर्वलोपः भवति। अदृष्ट ङसि जन ड, तदनन्तरम् अदृष्ट ज अ, अदृष्टज इति भवति। तदनन्तरम् अदृष्टज इति, अदृष्ट समान, अदृष्ट ङसि जन ड इति अलौकिकविग्रहः। तथा एकं रूपमिव अपरं रूपमपि अस्माभिः करणीयं, तावदेव इति। तत्र पञ्चम्यामजातौ इति तत्र विवरणमस्ति। पञ्चम्यामजातौ इति जातिशब्दवर्जिते पञ्चम्यन्ते उपपदे जनेः डः स्यात्। संस्कारजः, अदृष्टजः इति रूपद्वयम्। उपसर्गे च संज्ञायां
इति तत्र अपर एकं सूत्रम् उपसर्गे च संज्ञायाम् इति त्रिपदं सूत्रम् उपसर्गे च संज्ञायाम् इति त्रिपदं सूत्रमस्ति तत्र किं किमस्ति उपसर्गे इति सप्तमी एकवचनं च इति अव्ययं संज्ञायाम् इति सप्तमी एकवचनं संज्ञाया संज्ञार्थे विशेष विधानं क्रियते संज्ञा इति नाम कस्यचित् विशेष संज्ञा भवति तत्र उपसर्गे पूर्वे जन धातोः डः सप्तम्यां जनेर्डः डः इति सूत्रात् जनेर्डः इति अनुवर्तते विषयः जन धातुः अत्रापि जन धातुः अस्ति डप् प्रत्ययः अस्ति तर्हि उपसर्गे च संज्ञायां जनेः डः स्यात् उपसर्गे च उपपदे जनेः जनधातोः डप् प्रत्ययः भवति संज्ञायां विषये इति उपसर्गे च उपपदे जनेः डप् प्रत्ययः भवति संज्ञायां विषये इति तत्र सूत्रार्थः काशिकायाम् तत्र वैयाकरणसिद्धान्तकौमुद्यां किमपि तत्र विशेषतया विवरणं न दत्तं किमर्थम् इत्युक्ते तद् स्पष्टमस्ति तेन कारणेन उपसर्गे च इति जनेर्ड इति शेषः संज्ञायाम् इति समुदायोपाधिः इत्यपि अत्र उक्तमस्ति संज्ञायाम् इति संज्ञार्थे इति उपसर्गे उपपदे भूतकाले जनधातोः डप् प्रत्ययः भवति संज्ञायाः विषये इति अस्ति तत्र उदाहरणमस्ति प्रजा इति उदाहरणमस्ति प्रजा स्यात् तत्र पश्यतु प्रजा स्यात् सन्ततौ जने तत्र अमरकोशः तत्र दत्तः अस्ति प्रजा इति उदाहरणमस्ति प्रजा स्यात् सन्ततौ जने इति अमरकोशस्य वाक्यं तत्र अस्ति अर्थात् प्रजा शब्दस्य अर्थोऽपि दत्तः प्रजा इत्युक्ते सन्तति इत्यपि अर्थः अस्ति प्रजा इत्युक्ते जनः इत्यपि अर्थः अस्ति प्रजा इति यदा राजा भवति खलु तर्हि जन प्रजा इति भवति तस्य जनः इत्यर्थे तत्र कथं भवति प्रक्रिया अपि सरला प्रक्रिया तत्र प्र इति अस्ति जनधातु तदनन्तरं डप् प्रत्ययः इति अस्ति उपसर्गपूर्वकः अस्ति जनधातु अस्ति संज्ञा अस्ति प्रजा इति संज्ञा अस्ति तर्हि एवं भवति प्र इदानीं जन इत्यस्य टि लोपः ज अनन्तरम् अ एवं प्रातिपदिकं भवति तस्मात् स्त्रीत्व विवक्षा अस्ति इति कृत्वा टाप् प्रत्ययः भवति टाप् प्रत्ययः भवति चेत् तत्र एवं भवति प्रजा तत्र पुनः प्रजा इति भवति तस्मात् सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घः सुतिस्य पृक्तं हल् इति सूत्रेण लोपे प्रजा इति भवति रूपं प्रजा स्यात् सन्ततौ जने इति प्रजा इति रूपं भवति एकमेव उदाहरणं तत्र दत्तमस्ति तावदेव अस्ति तस्मिन् विषये वक्तव्यं जातिशब्दवर्जिते पञ्चम्यन्ते उपपदे जनेः डः स्यात् उपसर्गे च संज्ञायां प्रजा स्यात् सन्ततौ जने अनौ कर्मणि इति समानमस्ति जनधातोः विषयः डप् प्रत्ययः अनौ इति अस्ति अनु पूर्वात् इत्यर्थः अनौ कर्मणि इति द्विपदं सूत्रम् अनौ कर्मणि इति द्विपदं सूत्रम् तत्र किं भवति अनौ कर्मणि इत्यत्र अनु इति उपसर्गः सप्तमी एकवचनम् अनौ इति सप्तमी एकवचनं कर्मणि इति सप्तमी एकवचनं तदनन्तरं पुनः किमस्ति उपसर्गे जने डः कृत् एतत् सर्वम् अनुवर्तते
अनुपूर्वात् अनु इति उपसर्गः अनुपूर्वात् जनेः कर्मणि उपपते अनुपूर्वकम् अनन्तरं कर्मणि उपपते डप् प्रत्ययः स्यात् तत्र किं किं भवति अनु उपसर्गपूर्वक जन धातु भवति पूर्वं कर्मवाचकः उपपदरूपेण भवति कर्मवाचक शब्दः कर्मणि उपपते इति अस्ति तदर्थमेव अनौ कर्मणि इति दत्तं तर्हि निमित्तद्वयम् एकं तु जन धातु तस्य किं निमित्तम् अनु इति उपसर्गपूर्वक जन धातु अनन्तरं कर्मणि उपपते इति विषयद्वयम् कर्मणि अनुपूर्वात् जाते जनेः कर्मणि उपपते डप् प्रत्ययः भवति इति अर्थः डप् प्रत्ययः भवति पुंसाम् अनुजातः पुमनुजः इति एकम् उदाहरणं दत्तं पुंसाम् अनुजः पुमनुजः इति तत्र काशिकायां सिद्धान्तकौमुद्यां पुंसाम् अनुरुद्ध्य जाता इति पश्यतु पुंसाम् अनुरुद्ध्य जाता इति पुमनुजा इति अस्ति अर्थात् पुरुषस्य अनन्तरं या जाता स्त्री इत्यर्थे पुमनुजा इति अस्ति कश्चन पुरुषः जातः पुरुषस्य उत्तरं काचित् स्त्री जाता तर्हि सा किमस्ति पुमनुजा इति अस्ति पुमनुजा इति अस्ति तस्य शब्दः तत्र पुंस इति अस्ति खलु पुंसाम् अनुरुद्ध्य जाता इति अस्ति लौकिक विग्रहं तत्र किं भवति पुंस पुंस इति भवति खलु एव पुंस इति मूलशब्दः तत्र प्रातिपदिकं पुंस इति प्रातिपदिकं तदनन्तरं किं भवति पुंस इति प्रातिपदिकं पुनः पुंस इति प्रातिपदिकं तस्मात् अम् प्रत्ययः ज न धातु तदनन्तरं डप् प्रत्ययः अनु इति उपसर्गः पश्यतु एवं तत्र किं भवति अलौकिकविग्रहः भवति पुंसाम् इति अस्ति पुंस अम् अनु उपसर्गः जन धातु डप् प्रत्ययः एवं भवति जन धातु डप् प्रत्ययः तर्हि एवं स्थिते सति तत्र किं भवति तत्र अम् इत्यस्य तत्र अम् इत्यस्य लोपः भवति लुक्लोपः भवति तर्हि अवशिष्यते तत्र पुंस इति अम् लोपः जातः अनु जन एकत्र वयम् आनयामः अनु जन धातोः टेः लोपः तर्हि अनुज इति भवति किं भवति अनुज इति भवति अनुज इति भवति तदनन्तरं तत्र डप् प्रत्ययः अस्ति डप् प्रत्ययस्य तत्र किं भवति अकारः भवति एवं भवति तर्हि मिलित्वा पुंसनुज इति भवति मिलित्वा किं भवति पुंसनुज तत्र उपपदसमासादिकं भवति सकारस्य तत्र किं भवति इदानीम् उपपदसमासः भवति सकारस्य संयोगान्तस्य लोपः इति सूत्रेण सकारस्य लोपः भवति सकारस्य लोपः भवति चेत् तत्र पुम् इति भवति तदनन्तरम् अनुज इति भवति मिलित्वा पुमानुज इति प्रातिपदिकं भवति पुमनुजा इति स्त्रीलिङ्गम् अस्ति तत्र पुमनुज इति इदानीं प्रातिपदिकम् अभवत्
तदनन्तरं पुनः तत्र टापु प्रत्ययः, तर्हि टापु प्रत्यये आकार तत्र लोपे पूमानु पूमानु जा इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य हल्ङ्यादि लोपः, हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल इति सूत्रेण तत्र लोपे पुमनुजा इति प्रथमा एकवचनं रूपं। पुमनुजा, पुमनुजे, पुमनुजाः इति सिद्धरूपं। पुमनुजा, पुमनुजे, पुमनुजाः इति तत्र सिद्धरूपं भवति। एवं तावदेव तस्य सूत्रस्य विवरणम् अस्ति। किं सूत्रमस्ति? अनौ कर्मणि इति सूत्रम्। अनौ कर्मणि इति सूत्रं तत्र समाप्तम्। अन्येषु अपि दृश्यते इति अग्रिमं सूत्रम्। अन्येषु अपि दृश्यते। अन्येषु अपि दृश्यते। तत्र किमस्ति? अन्येषु अपि दृश्यते इत्युक्ते अन्येषु अपि उपपदेषु जनेः डः स्यात् इति उक्तम्। अर्थात् अन्येषु अपि उपपदेषु इदानीं केचन कानिचन उपपदानि तत्र उक्तानि भिन्नभिन्नसन्दर्भे तत्र, परन्तु इदानीम् आचार्यः किं वदति? अन्येषु अपि उपपदेषु, अर्थात् एतद् विहाय, अर्थात् बहुत्र ड विधायकसूत्रेषु उपपदानां विवरणं दत्तमस्ति, परन्तु तदतिरिच्य अन्यशब्देषु उपपदेषु अपि जनधातुतः अनन्तरम् अन्येभ्यः धातुभ्यः च उभयमपि अस्ति। भिन्न उपपदेषु जनधातोः अपि भवति, भिन्न उपपदेषु जनधातुम् अतिरिच्य अन्येभ्यः धातुभ्यः च किं भवति? डप् प्रत्ययः भवति इति तथा दृश्यते। तथा दृश्यते इति आचार्यस्य मतम्। अन्येषु अपि दृश्यते। तथा केवलं पूर्वोक्त उपपदानि एव इति न, अन्येभ्यः उपपदेभ्यः अपि जनधातोः डप् प्रत्ययः भवति। अन्येभ्यः उपपदेभ्यः जनुधातुं विहाय अन्येभ्यः अपि तत्र भवति इति। अन्येभ्यः धात्वन्तरादपि कारकान्तरेषु अपि क्वचित् इति तत्र अग्रे विवरणं दत्तमस्ति। भवन्तः पश्यतु। तेन किं भवति? अपिशब्दः किमर्थम् अत्र? अपिशब्दः सर्वोपाधिव्यभिचारार्थः इति उक्तम्। अर्थात् उपाधि अस्ति खलु, जनधातोः इति उपाधि, एतस्मिन् उपपदे इति उपाधि, सर्व उपाधि व्यभिचारार्थः अपिशब्दः। अपिशब्दग्रहणेन सर्वेषामपि उपाधिनां व्यभिचारः भवति। व्यभिचारः भवति इत्युक्ते न तत्र उपपद तेषु एव उपपदेषु इति न, अन्येषु उपपदेषु अपि भवति इति एकः आशयः। अपरन्तु अन्येभ्यः धातुभ्यः धात्वन्तरादपि डप् प्रत्ययः भवति इति। धात्वन्तरादपि कारकान्तरेषु अपि अन्यकारकार्थेपि भवति। तर्हि तत्र एवं तत्र किञ्चित् स्वातन्त्र्यम् अत्र आचार्यः कल्पयति। स्वातन्त्र्यं कल्पयति अत्र डप् प्रत्ययविधानविषये। एवं तथा लोके दृश्यते इति अस्ति। अजः इति उदाहरणम्। अजः इत्यत्र किं भवति? अजः इति किं? कः अर्थः? अजः नाम ब्रह्म। अजः नाम ब्रह्म। तत्र न जातः, न जातः इति विग्रहवाक्यमस्ति। न जातः, न जातः इति अजः। न जातः इत्यर्थे इति लौकिकविग्रहं। न जातः इति लौकिकविग्रहं भवति। अर्थात् न जातः इत्यस्य किं भवति? भवन्तः जानन्ति, तत्र समासः भवति खलु। न इति एतदव्ययं जनधातु
ड प्रत्ययः न इत्यस्य जन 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 इति भवति न अनन्तरं जन इति भवति न सॉरी न जन न भवति न ज इति भवति अन्टिलोपः भवति तत्सर्वं यथा पूर्वं भवति इदानीं किं भवति न प्लस् ज अन्वय यदा नै समासः भवति नै समासः भवति चेत् किं भवति समासः समासे सति उपपदसमासः तदनन्तरं न लोपो नञः इति तत्र नकारस्य लोपः भवति नकारस्य लोपः भवति चेत् किं भवति अज इति भवति तस्मात् सुप्रत्यये तत्र ऋत्वे विसर्गे तत्र अजः इति एवम् अजः इति अजो नाम ब्रह्म इत्यर्थः ईश्वरः इत्यर्थः तत्र अन्येष्वपि दृश्यते इति डप् प्रत्ययः अन्येष्वपि दृश्यते इति सूत्रेण डप् प्रत्ययः एवमेवम् अपरम् उदाहरणमपि तत्र अस्ति किं अन्य द्विजो ब्राह्मणः इति अस्ति द्विजो ब्राह्मणः द्विजः इति शब्दः द्विजः इति द्विजः अपि अस्ति ब्राह्मणजः अपि अस्ति द्विजः इति अस्ति द्विजः इत्यस्य कः अर्थः द्विः जातः इति अस्ति द्विजः ब्राह्मणः किमर्थं यदा एकवारं सः जातः भवति सर्वप्राणिषु इव तदनन्तरं तत्र किं भवति उपनयनानन्तरं सः मूलतः ब्राह्मण्यं प्राप्नोति ब्राह्मणः भवति उपनयन संस्कारानन्तरं तर्हि द्विवारं जन्म भवति द्विवारं जातः भवति इति कृत्वा द्विजः इति भवति पक्षिणामपि द्विजः इति भवति पक्षिणः अपि द्विजः भवन्ति किमर्थम् इत्युक्ते प्रथमम् अण्डरूपेण बहिरायाति तदनन्तरं पुनः पक्षिरूपं प्राप्नोति इति द्विजः इति पक्षिणः अपि पर्यायवाची शब्दः अस्ति तत्र किमस्ति द्विजः द्विः जातः इति द्विजः द्वि जन ड अभवत् तावदेव अस्ति तत्र विशेष विवरणं किं द्वि ज सुप्रत्ययः तत्र सुप्रत्ययस्य ऋत्वे विसर्गे द्विजः इति रूपं भवति एवमेवं ब्राह्मणजः इत्यपि अस्ति ब्राह्मणात् जातः इति ब्राह्मणशब्दः ब्राह्मणात् इति अस्ति खलु ब्राह्मणात् इति पञ्चमी अन्यकारकं तत्र पञ्चमी अस्ति चेत् ङसि प्रत्ययः भवति पञ्चमी अस्ति चेत् ङसि प्रत्ययः ङसि प्रत्यये सति पुनः एवं जन धातु अनन्तरं डप् प्रत्ययः तत्रापि किमपि नास्ति ओ ब्राह्मण इति शब्दः अस्ति तत्र ब्राह्मण इति शब्दः अस्ति क्षम्यताम् अन्यत् किमपि न अन्यत् इदानीं यथा पूर्वं ब्राह्मण शब्द सत्र समासः भवति ब्राह्मण अनन्तरं ज अभवत् जन धातु ब्राह्मणज इति ब्राह्मणज इति भवति ब्राह्मणज इति भवति सुप्रत्यये ऋत्वे विसर्गे ब्राह्मणजः इति तत्र एतदुक्तं तत्र तदनन्तरं किमस्ति तत्र अन्यधातुभ्यः अपि भवति इति तदुक्तमस्ति तत्र भवतां पुस्तके तत्र दृश्यते न किं भवति अन्येषु अपि दृश्येषु स्तेन धात्वन्तरात् अपि कारकान्तरेषु अपि दृश्यते इति अस्ति तेन धात्वन्तर अपि शब्दः सर्वोपाधि व्यभिचारार्थः विवरणं दत्तं मया तेन धात्वन्तरादपि कारकान्तरेषु अपि क्वचित् कुत्रचित् एवं रूपं भवति यथा उदाहरणं परितः खाता परिखा इति एकम् उदाहरणं परितः खाता इति अस्ति परिखा इति तत्र धातु अस्ति खनु धातु खनु अवधारणे इति धातु एषः धातु इतः पूर्वम् आगतः नास्ति इति मन्ये खनति खनतः खनन्ति इति उभयपदी अस्ति खनते खनेते खनन्ते इत्यपि भवति भुवादि प्रकरणे खनु धातु अवतारणे अर्थे भवति
अवधारणं डिग् इति अस्ति खलु यदा खनि इत्यादि वयं जानीमः खनि इति शब्दः यदा मैन् इत्यर्थे खनि तत्र पश्यतु तर्हि एतत् वयं दृष्टवन्तः तत्र केवलम् एतद् अन्येषु अपि दृश्यते तत्र परितः खाता परिखा इति अस्ति परितः खाता इति अर्थात् चतुर्षु भागेषु अपि खननं कृतमस्ति डिग् इति यदा चतुर्षु भागेषु अपि चारों ओर खुदी हुई इति तत् परिखा इति वदति यदा राजभवनादिकम् एवं कुर्वन्ति खलु चतुर्षु भागेषु परिखा निर्माणं भवति किमर्थम् इत्युक्ते तत्र पुनः अन्तः सामान्यतः कोऽपि शत्रुः आगन्तुं न शक्नोति तेन कारणेन तत्र एकं ब्रिड्ज् इव भवति तत् किं भवति एकं द्वारमिव तद्द्वारम् उद्घाटयति चेत् तत् परिखायाः उपरि आयाति तर्हि जनाः अन्तः बहिः गन्तुं शक्नुवन्ति यदा आवश्यकता समाप्ता भवति तद्द्वारं कीलितं भवति तद् तत्र यत् गर्तः अस्ति तस्य परिखा इत्युच्यते यदा यदा राजभवनादिषु किला इति वदति खलु तत्र तेषां चतुर्षु भागेषु भवति एतत् परिखा इति तत्र परि इति भवति परि अनन्तरं खन् परि इति उपसर्गः खन् इति धातु परिखन् इति भवति तस्मात् डप् प्रत्ययः अन्येषु अपि दृश्यते इति सूत्रेण तत्र डप् प्रत्ययः भवति अन्येषु अपि दृश्यते इति तत्र डप् प्रत्ययः भवति डप् प्रत्ययः भवति चेत् यथा पूर्वं तत्र डप् प्रत्ययस्य कारणेन तत्र खन् इत्यस्य टिलोपः तर्हि टिलोपः भवति चेत् ख इति अवशिष्येत अनन्तरम् आ अनन्तरं परि अनन्तरं तद् मिलित्वा ख इति भवति परिख इति भवति तस्मात् परिख इति स्थिते स्त्रीत्व विवक्षा अस्ति टाप् प्रत्ययः परिखा इति तत्र भवति तस्मात् सुप्रत्ययः सुप्रत्ययस्य लोपे परि सुप्रत्ययः हल्ङ्यादिलोपे परिखा इति रूपं भवति परिखा परिखा इति सिद्धरूपं भवति तावदेव तत्र इदानीं तत् सूत्रं पूर्णं समाप्तम् अन्येषु अपि दृश्यते अन्येषु अपि उपपदेषु जनेः डः स्यात् अजः द्विजः ब्राह्मणः ब्राह्मणजः अपिशब्दः सर्वोपाधि व्यभिचारार्थः तेन धात्वन्तरादपि कारकान्तरेषु अपि क्वचित् परितः खाता परिखा इतः परम् अग्रिममहत्वपूर्णः विषयः निष्ठा प्रत्यय विषये प्रतिपादनम् आरभ्यते निष्ठा इति एका संज्ञा अस्ति निष्ठा इति संज्ञा का कयोः संज्ञा अस्ति कृत प्रत्ययः अनन्तरं कृतवतु प्रत्ययः एतयोः द्वयोः संज्ञा अस्ति किम् एतयोः द्वयोः संज्ञा अस्ति निष्ठा इति निष्ठा इति संज्ञा कृत प्रत्ययः कृतवतु प्रत्ययः एतयोः द्वयोः संज्ञा अस्ति तत्र निष्ठा इति तत्र वयं यत्र अत्रापि एकवारं पश्यामः पश्यतु तत्र अनुवृत्ति कृत् इति अनुवर्तते कृत् प्रत्ययो इति तत्र कृतवतु निष्ठा इत्युक्तं स निष्ठा संज्ञकः प्रत्ययः भूते भवति इति भवन्तः जानन्ति कृतं कृतवान् भुक्तं भुक्तवान् इत्यादि इत्यादि निष्ठा विषये इदानीं बहूनि सूत्राणि अग्रे प्रतिपादितानि भवेयुः वयं पश्यामः तत्सर्वं केवलम् अत्र जानन्तु कृत अनन्तरं कृतवतु एतयोः द्वयोः प्रत्ययोः किं नाम उच्यते निष्ठा इति उच्यते निष्ठा प्रत्ययः निष्ठा संज्ञकः प्रत्ययः
भूते भवति। कस्मिन् अर्थे भवति? भूतार्थे भवति इति उक्तम्। भूतार्थवृत्तेः धातोः निष्ठा स्यात् इति उक्तम्। तत्र इदानीं तत्र किञ्चित् स्मरणं कर्तव्यमस्ति। तत्र भूतार्थवृत्तेः धातोः निष्ठा स्यात्, एतौ निष्ठासंज्ञौ स्तः इति तत्र सिद्धान्तकौमुदी एतौ निष्ठासंज्ञौ स्तः। परन्तु अत्र भूतार्थवृत्तेः धातोः निष्ठा स्यात् इति विवरणं दत्तमस्ति। ओ अहं किञ्चित् मम दोषः जातः। अहं निष्ठा इति सूत्रं तत्र दर्शितवान्, अनन्तरं कृतक्तवतु निष्ठा इति सूत्रस्य विवरणं कुर्वन् अस्मि। तत्र सूत्रं भिन्नं भिन्नमस्ति। एतत् सूत्रम् अस्ति वस्तुतः विवरणं मया कर्तव्यम् एतस्य सूत्रस्य, परन्तु निष्ठा इति सूत्रम् अहं दर्शयित्वा कृतक्तवतु निष्ठा इति सूत्रस्य विवरणं कुर्वन् अस्मि। क्षम्यताम्। कृतक्तवतु एतौ प्रत्ययो निष्ठासंज्ञकौ स्तः इति सूत्रार्थः। पश्यतु, एषः सूत्रार्थः एतस्य। कदा तथा कृतवतु इति एतौ प्रत्ययौ निष्ठासंज्ञकौ स्तः। एतयोः द्वयोः नाम निष्ठा इति। व्याकरणशास्त्रे वर्णानां शब्दानां च लघुरूपेण निर्देशार्थं काश्चन संज्ञाः निर्दिष्टाः सन्ति। भवन्तः जानन्ति संज्ञाः किमर्थम्? एतत् प्रथमाध्यायस्य प्रथमपादस्य 26तमं सूत्रमस्ति। अर्थात् प्रकरणं भिन्नं। संज्ञासूत्राणि प्रथमाध्याये एव आरम्भे एव भवन्ति संज्ञासूत्राणि बहुशः। तर्हि इदं सूत्रमपि कुत्र अस्ति? प्रथमाध्यायस्य प्रथमपादस्य 26तमं सूत्रमस्ति। अर्थः कृता अनन्तरं कृतवतु एतौ प्रत्ययौ निष्ठासंज्ञकौ स्तः इति अस्ति। तत्र व्याकरणशास्त्रे वर्णानां शब्दानां च लघुरूपेण निर्देशार्थं तत्र काश्चन संज्ञाः भवन्ति इति उक्तं। भवन्तः जानन्ति तत्। एतासु अन्यतमा अस्ति निष्ठा इति संज्ञा। कृता अनन्तरं कृतवतु एतयोः संज्ञा भवति, एतयोः प्रत्ययोः निष्ठा इति संज्ञा भवति इति उक्तं। किं किमस्ति इदानीं स्पष्टं जातम् इति मन्ये। अर्थात् एतयोः द्वयोः प्रत्ययोः नाम अस्ति निष्ठा। तर्हि कुत्रचित् इदानीम् अत्र निष्ठा प्रत्ययः भवति इति उच्यते, निष्ठा प्रत्ययः भवति इत्युच्यते चेत् कृता भवितुमर्हति, अन्यथा कृतवतु भवितुमर्हति इति अस्माभिः ज्ञातव्यम् इति अग्रे। कारण सर्वत्र इदानीं कृता कृतवतु इति न भवति। तत्र किं भवति? तत्र एवम् उच्येत, अर्थात् कृतप्रत्ययः भवति इति, निष्ठासंज्ञकः निष्ठाप्रत्ययः इति उच्येत। तर्हि निष्ठाप्रत्ययः इति यत्र श्रूयते तत्र अस्माभिः ज्ञातव्यं तत्र किम्? निष्ठासंज्ञायाः प्रयोगं कृत्वा अष्टाध्याय्यां भिन्नाः विधयः उक्ताः सन्ति। तदपि अस्ति, तस्य प्रयोजनमस्ति। पश्यतु, निष्ठासंज्ञायाः प्रयोगं कृत्वा अष्टाध्याय्यां भिन्नाः विधयः उक्ताः सन्ति। यथा दकारान्तधातोः परः निष्ठाप्रत्ययः विद्यते चेत् निष्ठाप्रत्ययस्य तकारस्य तथा धातोः अन्ते विद्यमानस्य दकारस्य उभयोरपि रदाभ्यां निष्ठातो नः पूर्वस्य च तः इत्यनेन सूत्रेण नकारादेशः भवति इति अस्ति। पठामः वयं तत् सूत्रम् इदानीं सत्वरम् अग्रे वयं पठामः। रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति। तेन कारणेन किं भवति? यदा भिदधातोः कृतप्रत्ययः भवति निष्ठा, तर्हि भिदधातोः कृतप्रत्ययः भवति चेत् दकारस्यापि नकारः भवति, तकारस्य स्थानेपि नकारः भवति। एवं भिन्नः इति शब्दः, भिन्नः, भिद प्लस् क्त भिन्न। तर्हि बहुषु स्थानेषु निष्ठा इति संज्ञायाः प्रयोगः अग्रे भवति। तदर्थं स्मरणार्थम् एतत् भवति। यदा पश्यतु, एतेषु सर्वेषु सूत्रेषु निष्ठा इति अस्ति। पश्यतु, अष्टाध्याय्यां निष्ठासंज्ञायाः साक्षात् प्रयोगः 14 सूत्रेषु कृतः अस्ति। निष्ठा लोकाभ्यनिष्ठा कलर्थनिष्ठा स्फायः स्फी निष्ठायां निष्ठा च द्व्यजनात्
निष्ठोपसर्गपूर्वमन्यतरस्यां निष्ठोपमानादन्यतरस्यां निष्ठायां सेटी निष्ठायाम् अन्यतदर्थे प्लादो निष्ठायां श्वीदितो निष्ठायां इन् निष्ठायां रथाभ्यां निष्ठातो नः पूर्वस्य च दः इति अनुवृत्तिरूपेण तु अन्येषु सूत्रेषु अपि अस्याः संज्ञायाः प्रयोगः भवितुम् अर्हति इति अस्ति। तत्रापि किञ्चित् प्रयोजनमपि उच्यते, तदपि दृष्ट्वा वयम् अग्रे गच्छामः। क्तवतु प्रत्यये इत्संज्ञक उकारस्य प्रयोजनं पश्यतु। क्तवतु प्रत्यये उकारे उकारः इत्संज्ञकः भवति। अस्य एकं प्रयोजनं तत्र किं भवति, उकार इत्संज्ञकः भवति चेत् उगितजां सर्वनामस्थाने अधातोः इत्यनेन सर्वनामस्थाने परे नुमागमः भवति। वस्तुतस्तु अस्मिन् प्रत्यये उकारस्य स्थाने इत्संज्ञकः ऋकारः स्थाप्यते चेत् क्तवतृ इति प्रत्ययः निर्मीयते चेदपि अनेनैव सूत्रेण नुमागमः भवितुम् अर्हति। तथापि अत्र पाणिनिना इत्संज्ञकः उकारः एव स्थाप्यते। अयम् उकारः अत्वसन्तस्य च अधातोः इति सूत्रेण प्रथमैकवचनस्य रूपे उपधादीर्घत्वं कारयितुं स्थापितः अस्ति इत्यपि किञ्चित् विवरणमस्ति। हलन्तपुल्लिङ्गप्रकरणं ये पठितवन्तः ते स्मरेयुः। अत्वसन्तस्य च अधातोः इति सूत्रं तत्र अस्ति। तस्य कारणेन कृतवान् इत्यादि रूपाणि भवन्ति, पठितवान् इत्यादि रूपाणि भवन्ति। तद् वयं यदा उदाहरणसन्दर्भे अहं तत्र इतोपि तस्य विवरणं करिष्यामि। पश्यतु अत्र पठितवान् इति नुमागमः भवति। अत्र पठितवान् हल्ङ्याभ्यो दीर्घात् पठितवान् इति भवति। तत्र अत्वसन्तस्य च धातोः इति सूत्रेण इति तत् प्रक्रिया विषयः अस्ति। प्रक्रिया सन्दर्भे अहं तद् वदामि। तदनन्तरं पश्यतु निष्ठा इति सूत्रं, निष्ठा इति अग्रिमं सूत्रं। तत्र एतद् उदाहरणं भवति। निष्ठा निष्ठा इति सूत्रं वयं पठितवन्तः। पूर्वमेव अहं विवरणं कृतवान् तस्य। भूतार्थवृत्तेर्धातोः निष्ठा स्यात् इति उक्तं। भूतार्थवृत्तेः धातोः निष्ठा स्यात्। धातोः भूतार्थत्वं दर्शयति। तत्र वयं जानीमः न, तत्र किमस्ति, स्नातं गतं पठितं पठितवान् इत्यादि एते सर्वाणि एतानि रूपाणि कस्मिन् अर्थे, भूतार्थे भवति, भूतकालार्थे भवति। भूतकालार्थं निष्ठा प्रत्ययद्वारा भूतकालार्थं दर्शयति। भवन्तः अत्र किं भवति, का भूधावी इत्यादिकं वदति। यदा क कर्मणि धातु साधित विशेषणम् इत्यादिकं वदति खलु, तदेव वस्तुतः अयं विषयः। तत्र पश्यामः, तत्र किञ्चित् विवरणमस्ति। तत्र तयोरेव कृत्यक्तखलर्थाः इति सूत्रं वयं पूर्वं पठितवन्तः। भवन्तः स्मरन्ति। कृतप्रत्ययस्य प्रयोगः कस्मिन् अर्थे भवति इति उक्तं। तत्र कर्मणि भवति। तयोरेव कृत्यक्तखलर्थाः इति एतत् सूत्रं वयम् इतः पूर्वं पठितवन्तः। स्मरन्ति भवन्तः? के प्रत्ययाः? कृत्यप्रत्ययाः, अनन्तरं क्तप्रत्ययः, अनन्तरं खलर्थप्रत्ययाः। एतद् आरम्भदिनेषु द्वितीयवर्गे वा तृतीयवर्गे मया प्रतिपादितमस्ति। एतत् तयोरेव कृत्यक्तखलर्थाः इति। अर्थात् कृत्यप्रत्ययाः, क्तप्रत्ययः, खलर्थप्रत्ययाः एते तयोरेव। तयोरेव इत्युक्ते भावकर्मणोरेव। तयोरेव इत्युक्ते भावार्थे कर्मार्थे क्तप्रत्ययः भवति, कृत्यप्रत्ययः भवन्ति, खलर्थप्रत्ययाः भवन्ति इति वयं पूर्वं पठितवन्तः। तस्मात् क्तवतु निष्ठा इति क्तवतु प्रत्यये निष्ठाप्रत्ययेषु क्तप्रत्ययः कस्मिन् अर्थे भवति? कर्मणि भवितुमर्हति, भावार्थे भवितुमर्हति। अनन्तरं तस्य क्तवतु प्रत्ययस्य तथा विषयः नास्ति। तत् कर्तरि कृत् इति सूत्रेण कर्तरि क्तवतु भवति। कर्तरि क्तवतु भवति। तदेव तत्र सूत्रे उक्तं। भवन्तः पश्यन्तु, तत्र
निष्ठासंज्ञकः प्रत्यये भूतो भवति पश्यतु तत्र तयोरेव इति भावकर्मणोः कृतः कर्तरिकृत् इति सूत्रेण तत्र किं भवति कर्तरिकृत् इति कृतवतु कृतवतु इत्यत्र उकौ इतौ उकौ इतौ उकौ इतौ इत्युक्ते कृत इत्यस्य ककारः तु इत्यस्य उकारः एतयोः द्वयोः लोपः भवति इत्संज्ञालोपः भवति लशक्वतद्धिते इति सूत्रेण कप् प्रत्ययस्य लोपः भवति अनन्तरं तत्र किं भवति तकार उत्तर उकारस्यापि उपदेशाजनुनासिक इति सूत्रेण लोपः भवति तर्हि उकारस्यापि लोपः अस्ति ककारस्यापि लोपः अस्ति इति उकौ इतौ इति उकावितौ एतत् उकौ इतौ अर्थात् तत्र अनुबन्धद्वयम् उकारः अनन्तरं ककारः इति अनुबन्धद्वयम् तर्हि तत्र प्रथमम् उदाहरणमस्ति स्नातं मया इति कृतप्रत्ययस्य उदाहरणमस्ति कृतप्रत्ययस्य उदाहरणमस्ति स्नातं एतत् सर्वम् उक्तं मया भूतार्थवृत्तेः धातोः निष्ठास्य तयोः इति भावकर्मणोः क्तः कर्तरिकृत् इति कर्तरिक्तवतु उकौ इतौ स्नातं मया इति कर्मणि प्रयोगः तत् कर्मणि भावे प्रयोगः तद् दर्शयितुं तत्र किमस्ति स्नातं मया इति दत्तमस्ति स्नुतः त्वया विष्णुः स्तुतः त्वया विष्णुः इति कर्मणि प्रयोगः कर्मार्थे भवति स्तुतः तत्र एकं स्नातम् इति भावे प्रयोगः दर्शितः भावार्थे कृतप्रत्ययः स्नुतः स्तुतः त्वया विष्णुः इति तत्र एक कर्मार्थे प्रयोगः तयोरेव इत्यस्य तद् दर्शयितुम् अनन्तरं कृतवान् इति उदाहरणं कृतवान् इति कृतवतु प्रत्ययस्य उदाहरणं विष्णुः विश्वं कृतवान् इति कर्तरिप्रयोगः एकैकस्य प्रक्रियां पश्यामः स्ना इति धातु कः धातुः अस्ति स्ना धातुः अस्ति स्ना धातु स्नातं मया इति उदाहरणं तत्र मूलतः धातुः भवति श्ना इति धातुः भवति श्ना धातुः श्ना धातु परन्तु तत्र नियमः अस्ति धात्वादेः शः सः इति धात्वादेः शः सः इति नियमानुसारं तत्र सकारः भवति आरम्भे सकारः भवति चेत् नकारस्य स्थाने नकारः भवति एवं स्ना इति धातुः भवति स्ना धातु पश्यतु स्पष्टमस्ति स्ना शौचै अदादि स्नाति स्नातः स्नान्ति स्नासि स्नातः स्नाता तत्र एवं प्रयोगः भवति तर्हि अस्माकं स्ना धातु कः प्रत्ययः कृतप्रत्ययः इति भवति ककारस्य लोपः स्ना त मिलित्वा स्नात इति भवति सुप्रत्ययः भावे प्रयोगे सर्वदा नपुंसकलिङ्गे भवति तद् भवन्तः जानन्ति तत्र भावे प्रयोगः भवति तद् वयं तस्मिन् समये पठितवन्तः भावे प्रयोगः भवति चेत् तत्र किं भवति तत्र सर्वदा नपुंसकलिङ्गे कृद्रूपाणां प्रयोगः तत्र किं स्नातम् इति अस्ति खलु तर्हि सुप्रत्ययस्य अमादेशः अतोऽम् इति सूत्रेण अमिपूर्वः इति पूर्वरूपे स्नातम् इति भवति तत्र एवम् अपरम् उदाहरणमस्ति तत्र स्तु धातु स्तुस्तवने ष्टुञ्जस्तुतौ इति धातुः अस्ति ष्टुञ्जस्तुतौ इति धातु ष्टुञ्जस्तुतौ इति धातोः तत्र किं भवति धात्वादेः शः सः इति स्तौति इति रूपम् उभयपदी अस्ति स्तुते सुवीते सुवाते इत्यपि अस्ति स्तवीति स्तुवीतः स्तुवन्ति तत्र रूपाणि अधिकानि सन्ति स्तौति स्तुतः स्तुवन्ति इति एकं स्तौषि स्तुतः स्तुथ स्तौमि स्तुवः स्तुमः इति अस्ति
तत्र पश्यतु, स्तु धातु तदनन्तरं कृतप्रत्ययः। स्तु धातु अकारलोपे ता स्तुत, स्तुत इति सुप्रत्ययः। सुप्रत्ययस्य स्तुतः त्वया विष्णुः इति, विष्णुः इति पुल्लिङ्गशब्दः, स्तुतः इति विष्णुः इति पुल्लिङ्गशब्दः, कर्मणि प्रयोगः, विष्णुः इति पुल्लिङ्गशब्दः, तेन कारणेन पुल्लिङ्गे प्रयोगः भवति, स्तुतः इति भवति। स्तुतः इति, स्तुतः त्वया विष्णुः इति अस्ति। तत्र विष्णुः विश्वं कृतवान् इति अस्ति। विष्णुः विश्वं कृतवान् इति उदाहरणं। तत्र विश्वं कृतवान् इति कः धातुः? कृ धातुः, कृतवान् इति कृ धातु। प्रत्ययः कृतवतु, प्रत्ययः कृतवतु। कृतवतु प्रत्यये किं भवति? कृतवतु प्रत्यये उकौ इतौ, उकौ इतौ, तर्हि किम् अवशिष्यते? तावत्, तावत् इति अवशिष्यते। कृतवत् इति अभवत्, प्रातिपदिकम् अभवत्। किं भवति प्रातिपदिकं? कृतवत् इति प्रातिपदिकं। तस्मात् सुप्रत्ययः किं रूपं? कृतवान् इति करणीयं। कृतवान्, तर्हि उगित् अस्ति, उगित् अस्ति, उगित् अस्ति चेत् उक् इत् भवति, उकित्, उकारः इत् भवति। उकित् भवति चेत् उगितजाम्, उगितजां सर्वनामस्थाने अधातोः इति सूत्रम्। एकं सूत्रमस्ति, उगितजां सर्वनामस्थाने च अधातोः इति। किं सूत्रम्? उगितचां सर्वनामस्थाने इति अस्ति खलु, एतत् सूत्रम्। उगितचां सर्वनामस्थाने च, सर्वनामस्थाने अधातोः, उगितचां सर्वनामस्थाने अधातोः इति तत्र सूत्रमस्ति। धातुभिन्नस्य उगित् शब्दस्य तथा अञ्च धातोः अङ्कस्य सर्वनामस्थाने परे नुमागमः भवति इति अस्ति। अत्र नुमागमविधायकं सूत्रम्। तत्र किं भवति इति पश्यामः। नुमागमः भवति चेत् नुमागमः कुत्र भवति? मितजो अन्त्यात् परः। मितजो अन्त्यात् परः इति तत्र अन्तिम अच् अनन्तरं भवति नुमागमः। अन्तिम अच् कृ त त व, यदा अन्तिम अच् भवति तदनन्तरं नुम आगमः, तदनन्तरम् एकवर्णः इतोपि अवशिष्यते, त इति अस्ति, सु इति अस्ति। नुमागमस्य तत्र अनुबन्धलोपः भवति, तर्हि अवशिष्यते कृ त व न त इति भवति। सत्यं खलु? तदनन्तरं सुप्रत्ययः इति भवति। कृ त व न त स इति भवति। पुनः अहम् इदानीं पूर्वम् उक्तवान्, अत्वसन्तस्य च अधातोः इति एकं सूत्रम्। अत्वसन्तस्य च अधातोः इति सूत्रमस्ति। पश्यतु, अत्वसन्तस्य च अधातोः इति सूत्रम्। अत्वसन्तस्य च अधातोः, तत्र किं भवति? तत्र सुप्रत्यये परे दीर्घः भवति, अङ्कस्य दीर्घः। अतु प्रत्ययान्तशब्दस्य तथा अस् यस्य अन्ते अस्ति तादृशस्य शब्दस्य अङ्गस्य उपधायाः प्रथमैकवचनस्य सुप्रत्यये परे दीर्घः भवति इति तत्र नियमः। तर्हि दीर्घः भवति चेत् किं भवति? अत्र अतु प्रत्ययान्तशब्दः कृतवत् इति अतु प्रत्ययान्तः शब्दः। तर्हि तस्य शब्दस्य अङ्कस्य उपधायाः दीर्घः भवति।
अत्वसन्तस्य च अताथोः इति। कृ त त व दीर्घः भवति खलु, व इति न भवति, इदानीं दीर्घः भवति तत्र। कृतवा न त अनन्तरं सु इति भवति। तत्र संयोगान्तस्य लोपः इति सूत्रेण तत्र इदानीं सुप्रत्ययस्य लोपः भवति। सुप्रत्ययस्य लोपः भवति चेत् कृ त वा न त इति भवति। तदनन्तरं पुनः संयोगान्तस्य लोपः इति सूत्रेण तकारस्य लोपः भवति। तर्हि कृत कृतवान् इति भवति, कृतवान् इति भवति, कृतवान् इति तत्र सिद्धरूपं भवति। पश्यतु, एतावत् एतस्य प्रक्रिया अस्ति। भवन्तः नोट् कृतवन्तः स्युः। कृतवानुमतस इति कृतवान् इति एतेन सह वयम् अत्र एतदेव विष्णुः विश्वं कृतवान् इति अस्ति। एतेन सह एतस्य सूत्रस्य विवरणम् अत्र समाप्तम्। इदानीं श्वः अस्माकं श्वः तु अस्माकम् एषः वर्गः न भवति, सन्धिवर्गः भवति। श्वः विसर्गसन्धिविषयः भविष्यति श्वः। अस्तु। शान्तिरन्ध्रेण सर्वे सन्तु निरामयाः सर्वे भद्राणि निरामया पश्यन्तु मा सर्वे भद्राणि पश्यन्तु